श्रीनाम रामायणं सुब्रह्मपरात्पर राम कालात्मक परमेश्वर राम शेषतल्पसुखनित्रितराम ब्रह्मात्यमरप्रार्थितराम चण्टकिरणकुलमण्टनराम कोरताटकातकरां मारीचातिनिपातकरां कौसिकमघसंरक्षकरां श्रीमदहल्योत्तारकरां गौतममुनिसम्पूजितरां सुरमुनिवरगनसंस्तुतरां नाविकधावितमृदुपतरां मिथिलापुरजनमोहकरां विदेहमानसरञ्चकरां त्रयम्बग सीतार्पितवरमालिकरां कृतवैवाहिककौतुकरां पार्गवतर्पविनाशकरां श्रीमदयोपालकराम् अगणितगुणगणपूषितराम् अवनीतनया कामितरां राकाचन्द्रसमाननरां पितृवाक्यार्चितकाननराम् प्रियगुहविनिवेदित पतरां तत्साालित निज मृदुपतरां भरत्वाजमुखानन्तकरां चित्रकूढा त्रिनिकेतनरां कैकेयीदनयार्चितरां विरचित निज तण्टकवनजनपावनरां दुष्टविरातविनाचनरां सरभङ्गसुदीक्षिण अर्चितराम् अगस्त्यानुक्रगवर्तितरां कृत्रादिमसंसेवितरां पञ्चवटीतटसूस्थितरां शूर्पण कार्तिवितायकरां सीताप्रियहनुनानुकराम् मारीचार्ति कृता सुकरां सबरीततपलाचनराम। कृत्रादिभगदिदायकरां सबरी दत्तपलाचनरां नदसुग्रीवापीष्टतराम् कर्वितवालिसंहारकरां वानरदूदप्रेषकरां हितगरलक्ष्मणसंयुतरां कविवरसन्तृतरां तत्कदि विघ्नत्वं सकरां सीता प्राणातारकरां दुष्टदसाननदूषितरां शिष्टहनुमाद्भूषितरां सीतावेदितकाकावनरां काका कृदसोटामणितर्सनराम् कपिबरवचनाश्वासितरां रावणनितनप्रस्थितरां वानरसैन्यसमावृतरां शोषितः सरिति सातितरां विभीषणाभयतायकरां पर्वत कुम्भकर्णसिरचेतकरां राक्षसङ्गमर्तकराम् अहिमहि रावणचारणरां संस्कृततसमुखरावणरां विधिभवमुखसुरसंस्तुतरां कस्थितदशरथवीक्षितरां सीतादर्शनमोतितरां निषिक्तविभिषण नतरां भरत्वाजाभिनिषेवनराम् भरदप्राणाप्रियकररां साकेतपुरीभूषणरां सकलस्वीयसमानतरां रत्नलसत्पीडास्तितरां पट्टाभिषेकालङ्कृतरां पार्थिवकुलसम्मानितरां विभीषणार्पितरङ्करां कीसकुलानुग्रहकर रां सकलजीवसंरक्षकरां समस्तलोकातारकराम् आकतमुनिकन संस्तुतरां विश्रुतसकण्ठोत्पवरां सीतालङ्कन निर्भृतरां निधिसुरक्षित जनपतरां विपिन त्याजित जन गजरां अश्वमेधक्रदुदीक्षितराम्

तेजोमय निजरूपकरां संसृतिबन्ध विमोचकरां धर्मस्थावनतत्पररां भक्तिपरायण मुक्तितरां सर्वचराचर बालकरां सर्वभवामय राम राम जय राजा राम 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 जय राम। भयहर मङ्गल दशरथ राम जय जय मङ्गल मंगल कर जय मङ्गल राम सङ्कट सुभ विभबोधय राम आनन्दामृत वर्षक राम आश्रित वत्सल जय जय राम रघुपतिराघव राजाराम पतित पावन सीताराम राघव राजा राम पतितपावन सीताराम पतितपावन सीताराम